व्याख्या मुद्रां करसरसिजैः पुस्तकं शंखचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशुविप्लावजन्माम् आविर्भूयाद् मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। भूवादयो धातवः इति सूत्रस्य व्याख्यानं चलति साम्प्रतम्। ह्यस्तने तत्र क्रियास्वरूप विषये विमर्शः सञ्जातः। भगवान् भाष्यकारः प्रतिपादयति क्रियानाम इयम् अत्यन्ता अपरिदृष्टा अशक्या पिण्डीभूता निर्दर्शयितुं यथा गर्भो निर्लुठितः स असौ अनुमानगम्य। अर्थात क्रियायाः साक्षात्कारः कथं भवितुमर्हति, कीदृशी सा अत्यंत अपरिदृष्टा। तो अत्यधिक प्रयत्न विधेनानापि विधानेन अपि स द्रष्टुम् अशक्या वर्तते, अपरिदृष्टा चेत् तत्समूह रूपस्य दर्शनं स्यात्। यथा परमाणवः भवन्ति, पृथिव्याः परमाणवः, जलस्य परमाणवः, एवमेव तत्र तेजसः परमाणवः वर्तन्ते। तेषां प्रत्येकं दर्शनं तु सम्भवं नास्ति, किन्तु यदा त्रिश्रेणु इत्यावस्था भवति तेषां पिण्डीभूततया, तदा तेषां दर्शनं कर्तुं शक्यते। किन्तु एवं भूता इयं क्रिया यत् पिण्डीभूता अपि निर्दर्शयितुम् अशक्या भवति। यथा गर्भः निर्लुठितः, यथा गर्भस्थः शिशुः तत्र गर्भे विद्यमानोऽपि न दृश्यते, यदा बहिः निस्सरति तदा दृश्यते। एवमेव एषा क्रिया अपि तस्य परिणामः दृश्यते, क्रियायाः स्वरूपं नैव दृश्यते। अतएव कथम् एतस्याः क्रियायाः ज्ञानं भवेत् इति कृत्वा भाष्यकारः प्रतिपादयति सा असौ अनुमानगम्या इति भाष्यग्रन्थः। एतस्य भाष्यग्रन्थस्य व्याख्यानम् अतीव शोभनतया आचार्येण प्रदीपकारेण कैयटेन अथ च भट्टनागेशेन सम्यक्तया विहितं। तेषामपि कथनस्य विचारः करणीयः। अतएव उच्यते पूर्वं प्रदीपग्रन्थः, अत्र क्रियायाः प्रयोगः कीदृशः भवति पूर्वम्। यद्यपि क्रिया विषये तत्र याः क्रियाः सन्ति तासां बोधकः धातुः भवति, सः धातुः भवति, अनेके धातवः वर्तन्ते। किन्तु प्रकृतिमात्रस्य प्रयोगाभावात् पदस्य प्रयोगः भवति। तो पदस्य प्रयोगस्य सत्त्वात् अतः क्रियाबोधकं पदं किं तिङन्तं पदम्। अतएव अत्र कथयति अख्यात पदवाच्या पूर्वापरिभूतावयवा साध्यमानावस्था भूत भविष्यत् वर्तमान सदसदनेकावयव समूह रूपा सद्वस्तु विषयेन्द्रियग्राह्य अनुभवतीत्यर्थः। अशक्या पिण्डीभूता निर्दर्शयितुम् इत्यस्य व्याख्यानं वर्तते।
संभूता क्रिया आख्यात पदवाच्य आख्यातम नाम तिगंतम तिगंत पदवाच्य पुनः कीदृशी पूर्वापरिभूतावयवा तस्य कश्चन पूर्वभाव कश्चन पश्चात भाव पूर्वापरिभूतावयव यथा पचति इत्युक्ते तत्र अग्नेन्धन संयोगं विदधाति तत्र तण्डुलादीनां स्वच्छतां विदधाति एवं गोधूमचूर्णस्य तत्र आर्द्रीकरणं तस्य पीडनं च विदधाति शाकस्य शुद्धतां विदधाति एतेषु सर्वेषु कार्येषु क्रियमाणेषु तत्र यः कश्चन पृच्छति किं करोति भवान् तदा पचामि इति कथयति तो एवं पूर्वापरिभूत अवयव रूपा सा क्रिया वर्तते साध्यमानावस्था वर्तते अर्थात तस्मिन् समये क्रिया चलत्येव सिद्धा न भवति साध्यमानावस्था तत्र भूत कालावच्छिन्ना भवति भविष्यत् कालावच्छिन्ना भवति वर्तमान कालावच्छिन्ना भवति एवं भूत भविष्यत् वर्तमान सद असद सद्रूपायि वर्तते असद रूपायि वर्तते तो सदसद अनेकावयव समूह रूपा तत्र सदवस्तु विषयेन्द्रिय ग्राह्य न भवति इत्यर्थः एवमेव पिंडीभूता इत्यस्य यथा अस्माभिः व्याख्यातम् यथा प्रमाणवः तत्र प्रत्येकं प्रमाणवः तत्र एकम् एकं परमाणुमादाय तस्य प्रत्यक्षीकरणं न कर्तुं शक्यते यथा परमाणवः पिण्डीभूताः उपलभ्यन्ते किन्तु न केवलाः न उपलभ्यन्ते तदम् एवम् अर्थात् यथा पिण्डीभावः परमाणूनां भवितुमर्हति तथा क्रियायाः पिण्डीभावत्वं न भवितुमर्हति इति पिण्डीभावाभावात् क्रिया न प्रत्यक्षा इत्यर्थः इति कैयटः व्याख्याति गर्भो निर्लुठितः इत्यस्य व्याख्यानमस्ति यथा कुक्षिस्थः गर्भः अप्रत्यक्षः तथा क्रिया इत्यर्थः तथा कुक्षिस्थः गर्भस्थः शिशुः अप्रत्यक्षः नैव दृश्यते केवलम् उदरमेव दृश्यते तदैव अत्र क्रियापि अप्रत्यक्षा वर्तते यथा गर्भः अस्ति न दृश्यते तेन गर्भः नास्ति इति वक्तुं शक्यते तथैव क्रिया अस्ति न दृश्यते अथवा क्रिया नास्ति इति वक्तुं शक्यते क्रियापि विद्यते एव इति एकं व्याख्यानम् अपरं व्याख्यान अथवेत्यादिना कैयटः विदधाति यथा निर्लुठितः निर्गतः कुक्षेः गर्भः प्रत्यक्षः नैवं क्रिया वैधर्मेण दृष्टान्त यदा निर्लुठितः निर्गतः कुक्षेः निर्गतः गर्भः प्रत्यक्षः भवति नैव तथा क्रिया कदाचित् प्रत्यक्षा भवति इति वैधर्मेण दृष्टान्त इति व्याख्यानं विदधाति सा असौ अनुमानगम्या एतस्य व्याख्यानम् उच्यते या पूर्वमुक्ता सा असौ तो सा इति पदेन पूर्वोक्तस्य कथनं या पूर्वमुक्ता क्रिया नाम अत्यंता अपरिदृष्टा अशक्या पिण्डीभूतान्तिरेषु एवं रूपेण या क्रिया प्रतिपादिता सा असौ तत्र प्रत्यक्षेण तत्र तस्य ज्ञानं भवति तस्याः ज्ञानं भवतु इति कृत्वा असौ अनुमानेन प्रतीयते इत्यर्थः तो एवं रूपेण कैयटस्य व्याख्यानं वर्तते किञ्चित् स्पष्टतया व्याख्यानं विलक्षणतया व्याख्यानं वर्तते नागेशभट्टस्य तस्यापि ज्ञानमस्माभिः करणीयम् अत्यन्ता अपरिदृष्टा इति कैयटपङ्क्तेः व्याख्यानं विदधाति परेण प्रमाणेन प्रत्यक्षेण अत्यन्तम् अवयवशः समूहरूपेण च अदृष्टा परेण प्रमाणेन परम प्रमाणं किं भवति प्रत्यक्षं प्रमाणं प्रायः जानाति ये तं न दृश्यते तन्न ज्ञायते अतएव परम प्रमाणं तत् कथ्यते अपि च प्रत्यक्षं प्रमाणमेव मूलं भवति अनुमानप्रमाणस्य यतो हि अनुमानप्रमाणविषयेपि पूर्वं व्याप्तिज्ञानं
अनन्तरं परामर्शः, अनन्तरं तत्र अनुमितिर्भवति। अतः प्रत्यक्षज्ञानं विना तत्र व्याप्तिज्ञानं न भवितुमर्हति। यदा चत्वरे गोष्ठे एवं तत्र महानसे अग्निधूमयोः संयोगं दृष्ट्वैव तत्र कश्चन जानाति यत्र धूमस्तत्र तत्र अग्निः इति व्याप्तिर्ज्ञानं भवति। वन्यव्याप् धूमान् पर्वतः इत्याकारकं व्याप्तिज्ञानं भवति। अनन्तरं तत्र यदा अविच्छिन्नां धूमरेखां पर्वते गत्वा पश्यति तदा तां धूमरेखां दृष्ट्वा तस्य व्याप्तिं स्मरति सः, यत्र यत्र धूमस्तत्र तत्र अग्निः। तदा तस्य परामर्शः भवति, यतोहि अयं पर्वतः धूमान् अतो तत्र वह्निव्याप्ति अतो अत्र अयं वह्निमान्, अतः वह्निमान् पर्वतः इत्याकारिका कारिका अनुमतिर्भवति। अत्र प्रत्यक्षमेव न भवति तर्हि अनुमानस्य का अवस्था, कथम् अत्र अनुमानस्य स्थितिः स्यात् इति विषये तावत् प्रश्नः, तस्य समाधानं कीदृशम् इति अग्रे वक्ष्यते। अत्र इयं क्रिया अत्यन्ता तत्र अपरिदृष्टा वर्तते। अवयवरूपेण समूहरूपेण वा कथमपि तस्य दर्शनं न भवितुमर्हति। या पूर्वम् उक्ता सा असौ न तत्र परेण प्रमाणे प्रत्यक्षेण। तो एवं प्रत्यक्ष ज्ञानम् अनुमिति ज्ञानं प्रत्यपि कारणं वर्तते। एवमेव तत्र उपमान विषये अपि गो सदृशो गवयः इति कृत्य यदा गोः दर्शनं न भवति तत्र तत्सदृशत्वेन गवयस्य ज्ञानं कथं स्यात्। एवमपि शब्दविषये यावत् तत्र श्रोत्रेन्द्रियेण शब्दस्य प्रत्यक्षं न स्यात् तावत् शब्दस्य प्रमाणत्वेन ग्रहणं कथं स्यात्। यानि यानि अन्यानि प्रमाणानि सन्ति तानि सर्वाणि तत्र तेषाम् उपजीव्यतया प्रत्यक्ष प्रमाणं वर्तते। अतएव परेण प्रमाणेन प्रत्यक्षेण इति कथनं तत्र आचार्याणां नागेशभट्टानां वर्तते। अत्यन्तम् अवयवशः समूहरूपेण, अवयवशः समूहरूपेण च अदृष्टा इत्यर्थः। तत्र निर्दशनस्य अशक्यत्वे। तत्र कथं तस्य निदर्शनं स्यात्, यदा अत्यन्तं परिदृष्टस्य निर्देशोऽपि न स्यात्। सद्वस्तुनः एव निर्देशः भवितुमर्हति, असद्वस्तुनः निर्देशः कथं भवितुमर्हेत् इति प्रश्नः। एतस्य विषये कथयति तत्र व्याख्याति आख्यातपदवाच्या पूर्वा परिभूतावयवस्य अध्यमानावस्था एवं रूपेण तत्र व्याख्यातं यथा कैयटे तत् उच्यते। तत्र प्रत्यक्षत्वे हेतुः अनेकावयवरूपत्वम्। भिन्नाः अवयवः तस्य वर्तन्ते, तच्च किन्तु तत्र अनेकावयवत्वरूपं घटादिष्वपि दृश्यते। तेन किं तदा उच्यते तत्र सदसदनेकावयव समूहरूपा। सदसद अनेक रूपा एतस्य किं तार्क्यं। तदुत्पादकं वर्तते समूहरूपा अतएव सदवस्तु विषयेन्द्रिय ग्राह्य न भवति। तत्र उत्पादकं वर्तते भूतेत्यादि। अत्र पिंडीभूत यथा प्रमाणः पिंडीभूत उपलभ्यते न केवलः पिंडीभाव भावात् इत्येवम् उत्पादितं वर्तते। समूह व्यवहार कथं भवति, यदा न दृश्यते सदसनेकावयव समूह रूपा। यदा दृश्यते दृष्टस्य वस्तुनः एव समूह रूपस्यापि आकलनं कर्तुं शक्यते। यदा न दृश्यते तो इदं वस्तु अवयव रूपं वा समूह रूपं वा एतस्य ज्ञानं कथं भवितुमर्हति।
तस्मिन् विषये नागेशः प्रतिपादयति समूह व्यवहारः बुद्धिकृतः विकल्प एरूप एव। बुद्धिकृतः विकल्प रूपः वर्तते, वास्तवः नास्ति। एवमेव अत्र प्रश्नः भवति अतीत प्रयोगे सर्वेषाम् अतीतत्वात् भविष्यति सर्वेषां भावित्वात् च कथं सर्वत्र त्रैरूप्यम् अत्र उक्तं पूर्वं वर्तते भूत भविष्यत् वर्तमान सदनेकावयव समूह रूपा इति कैयट् पंक्ति तस्य विषये वर्तते। अतीत प्रयोगे सर्वेषाम् अतीतत्व अतीत प्रयोगः यदा भवति सर्वे तत्र अतीतः भवन्ति, भविष्यत् प्रयोगे सर्वेषां भावित्वं भवति। तो कथं सर्वत्र त्रैरूप्यस्य ज्ञानं भवति उच्यते पूर्वापरिभूत। पूर्व जैसे पूर्व प्रयोगः स भविष्यत् या यस्य अपर प्रयोगः पूर्वापरभूत तत्र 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 अपरभूत इत्यस्य पूर्व अपरिभूत। तो पूर्व अपर भूत पूर्वापरिभूत, तो पूर्व इत्यनेन भविष्यत् कालस्य, अपर इत्यस्य वर्तमान कालस्य, भूत इत्यस्य भूत कालस्य एवं तत्र ज्ञानम्, अथवा पूर्व इत्यनेन भविष्यत् कालस्य, अपर इत्यनेन तत्र परात् प्रत्परात् तत्र वर्तमानात् भिन्नः या तत्र पूर्वात् भिन्नः अपरः अर्थात पूर्व व्यतिरिक्तः भविष्यत् व्यतिरिक्तः कः भवति वर्तमानकालः भूतकालश्च एवं रूपेण व्याख्यानं भवितुमर्हति। पूर्वापरिभूतेति तत्ते बीजमाह तत्र भूत भविष्य वर्तमानं कथं भवति तस्मिन् विषये साध्यमानतया उच्यते। साध्यमानावस्था एव भूत भविष्यत् वर्तमान सदनेकावस्था रूपा तत्र भवति। एवं रूपेण तत्र वर्तमान विषयेपि तत्त्वम् एव उत्पाद्यं तत्त्वं न साध्यावस्थायामेव वर्तमानस्यापि स्थितिर् भवति इत्यर्थः। अत्र विषये कथयति तत्र पूर्वं यावत् वर्तमानस्य बोधः न भवति तावत् भूतस्य बोधः न भवति, भविष्यत् कालस्य बोधः न भवति इति कृत्वा वर्तमानत्वं नाम किं तत् प्रतिपादयति। प्रारब्धा परिसमाप्तत्वं वर्तमानत्वं। प्रारब्धा परिसमाप्तत्व वर्तमानत्वम् इति लक्षणं कथम् उपपद्यते। कारणमस्ति न तु एकत्र क्षणे तत्त्वं सम्भवति, एकस्मिन् क्षणे एव तत्र वर्तमानत्वं सम्भवं नास्ति। कथं यतोहि तत्र क्षणात्मकः कालः अतीव न्यूनः भवति, क्षणविषयेपि चिन्तनं वर्तते। यदा अस्माकं तत्र पक्ष्माणां नेत्रपक्ष्मणां स्वभावतः निपतनम् उत्पतनं वा भवति, उत्पतनस्य यः कालः अथवा पतनस्य यत् कालः सः क्षणात्मकः कालः कथ्यते। तो पश्य मृगो धावति एवं यद् वाक्यं तर्हि यस्मिन् क्षणे पश्य इति ब्रवीति तत्क्षणं सः क्षणः भिन्नः। मृगो धावति इत्यत्र सः भिन्नः क्षणः। तर्हि प्रथमे पदे एव क्षणः समाप्तः या क्षणं समाप्तं तत्र पुनः तत्र वर्तमानस्य कालस्य प्रयोगानापत्तिः स्यात्, यतोहि तत्र भिन्नः क्षणः भवति। तो एवं तत्र धावति इति प्रयोगस्यैव अनापत्तिः स्यात्, प्रयोगः न स्यात् तादृशः। अतः क्षणात्मकः कालः वर्तमानत्वे न गृह्यते, न त्वेकत्र क्षणे तत्त्वं सम्भवति। तस्मात् आरब्धत्वम् अतीत क्षणम्, तस्मात् आरब्धत्वम् अतीत क्षणमादाय, आरब्धत्वम् अतीत क्षणमादाय भवति। एवं असमाप्तत्वं भविष्य क्षणमादाय भवति। अर्थात या क्रिया वर्तते यस्मिन् क्षणे सा क्रिया आरब्धा तम आद्य क्षणमादाय
अनन्तरं यदा क्रिया समाप्यते तत्र तदाश्रयीभूतं भूतक्षणमात्मकं कालमादाय अत्र आरब्धा परिसमाप्तत्वम् इति प्रारब्धा परिसमाप्तत्वम् एवं रूपेण एतस्य वर्तमानकालस्य लक्षणं कृतं वर्तते। तो एवं असमाप्तं तु भविष्यक्षणमादाय इत्येव समर्थनीयम्। क्षणाः एव च क्रियाधाराः। क्षणशब्दः पुल्लिङ्गः, क्षणः एव क्रियाधाराः, न च तावत् कालसम्बन्धः एव वर्तमानत्वम्। एवं तत्तत्कालसम्बन्धत्वं वर्तमानत्वम् इति लक्षणं न भवितुमर्हति। कथं न भवितुमर्हति? यथा पूर्वम् अस्माभिः उक्तम्, एवं हि परं प्रति पश्य मृगो धावति शब्दप्रयोगानुपपत्तेः न हि स्वज्ञानप्रभृतिपरज्ञानपर्यन्तम् एकः क्षणः अस्ति। स्वज्ञानप्रभृति स्वज्ञानात् आरभ्य परज्ञानपर्यन्तम् एकः क्षणः न भवितुमर्हति। समूहरूपत्ते तु अवयवान्तरावच्छेदेन स्वानुभूतां वर्तमानताम् अवयवान्तरावच्छेदेन परं प्रतिबोधयितुं तदुपपत्ते। अतः तत्र कारणमस्ति, न हि तत्र समूहरूपत्ते तु अवयवान्तरावच्छेदे। यदा समूहरूपः गृह्यते तस्य क्षणस्य कालस्य, तत्र समूहरूपत्ते तु अवयवान्तरावच्छेदेन स्वानुभूतां वर्तमानताम् अवयवान्तरावच्छेदेन परं बोधयितुं यावत् स्वरूपं समूहस्य उपयोगी भवति तावत् गृह्यते। तावत् स्वरूपं किमस्ति? तावत् स्वरूपं तदेव यत् आरब्धत्वम् अतिक्षणमादाय असमाप्तत्वं भविष्यक्षणमादाय यः कालः अवतिष्ठते सः कालः एव वर्तमानकालः वक्तुं शक्यते। एवं रूपेण एतत् स्वरूपं व्याख्यातम्। अग्रे व्याख्याति बिलाद् बिलं प्रविशति सर्पे किंचित् अवयवच्छेदेन सर्पन् अनुभवतः अवयवान्तरावच्छेदेन तं दर्शयितुं सर्पं पश्य इति प्रयोगः। यदा एकस्मात् बिलात् सर्पः तत्र अन्यत् बिलं प्रविशति, तो तत्र सर्पे किंचित् अवयवच्छेदेन सर्पम् अनुभवतः। तत्र यदा तत्र निस्सरति तत्र निस्सरितं सर्पं पश्यति। अनन्तरं यदा बिलं प्रविशति तदा सर्पं पश्यति। तो किंचित् अवयवच्छेदेन सर्पम् अनुभवतः अवयवान्तरावच्छेदेन तं दर्शयितुं सर्पं पश्य इति यथा प्रयोगः भवति तथा अत्र ज्ञानं करणीयम्। वस्तूनि विषयाणि येषाम् इन्द्रियाणां तद्बाह्याः न इत्यर्थः। अत्र नागेशभट्टेन विषयाणि इति नपुंसकत्वेन विषयशब्दस्य उच्चारणं कृतं वर्तते। सद्वस्तूनि विषयाणि। अत्र विषयाणि इति कथं भवितुमर्हति? किं नागेशस्य अयं प्रयोगः असाधुर्वा अथवा एतस्य साधुता कथञ्चित् भवितुमर्हति? तत्र विषयण्वन्ति स्वात्मकतया विषयणं निरूपयन्ति बध्नन्ति वा इति विषयः। विपूर्वक क्षीय बंधने धातोः तत्र नन्दिगृहपचादिभ्यो लोडिन्य च इति सूत्रेण पचादि विषये एतस्य पाठं मत्वा अत्र कर्तरि अच् प्रत्ययः। यथा कर्ता भवति तथा अत्र अयं शब्दः प्रवृत्ते। अत्र वस्तूनि तत्र कर्तृरूपेण अभिमतानि सन्ति। अस्माद्धेतोः अत्र विषयाणि वस्तूनि विषयाणि इति नपुंसकलिङ्गत्वम् एतस्य वर्तते। अथवा
अत्र विषीयते इति विषय यदा घञ् प्रत्ययः यदा भवति भावे घञ् प्रत्ययः तथा विषयः सामान्य रूपेण यदा अच् प्रत्ययः स्वीक्रियते तदा विषय शब्दः त्रिषु अपि लिंगेषु भवितुमर्हति एवं वक्तुं शक्यते। अतएव सद्वस्तूनि विषयाणि येषाम् इन्द्रियाणां तद्बाह्या इत्यर्थः। सद्वस्तूनि विषयाणि येषाम् इन्द्रियाणां भवति तद्बाह्या क्रिया एषा भवति। तद्बाह्या नो इत्यर्थः। अतः सद् असत् सद्वस्तीति एतस्मिन् विषये तत्र उच्यते। अत्र एवं तत्र तत्र सदसत् अनेकावयवरूपा इत्यत्र सद्वस्तु इति तत्र सद्वस्तूनि विषयाणि येषाम् इन्द्रियाणां तद्बाह्यानाम् अर्थात् तस्मात् बाह्या एषा क्रिया न वर्तते। ननु यदि पुण्डीभूता क्रिया कुतो न निर्देशुं शक्या इत्युच्यते एतस्य विषये पिण्डीभूता कार्यात्मना स्थिता इत्यर्थः। अनेन दृष्टान्तेन परमाणुवद अवयव क्रियाणामपि अप्रत्यक्षत्वं सूचितम् इति। अत्र तत्र यथा गर्भो निर्लुठितः अत्र गर्भो निर्लुठितः इत्यस्य विषये सन्धिविच्छेदः द्विधा भवितुमर्हति। गर्भः निर्लुठितः इति एकः सन्धिविच्छेदः, अपरः गर्भः अनिर्लुठितः। गर्भो निर्लुठितः अत्र पूर्वरूप सन्धि अत्र भवितुमर्हति। एवं रूपेण अत्र नागेशभट्टः कथयति। आद्ये अनिर्लुठितः इति छेदः, द्वितीये निर्लुठितः इति छेदः। निष्क्रान्तः इति तदर्थः तत्र निष्क्रान्तः इति निर्लुठितः इत्यस्य अर्थः भवति। यदा निर्लुठितः इति छेदः भवति, अनिर्लुठितः तत्र अभेदः इत्यर्थः भवति। तो अत्यन्त अपरिदृष्टेन दृष्टत्वेन अवयवरूपेणापि अप्रत्यक्षत्वम्। तो अवयवरूपाणि अप्रत्यक्षम् एवं तद् अवयवानां कथं क्षणरूपत्वात् अतएव अप्रत्यक्षत्वम्। पश्य मृगो धावति इत्यादौ तर्हि कथं ज्ञानं स्यात्? तदनुमापक फलपरमेव इत्युच्यते। फलपरमेव तस्य स्वरूपं भवति। तो एवं क्रिया अत्र अत्यन्तापरिदृष्टरूपा एव ज्ञायते। वर्तमाने लट् इति सूत्रस्य भाष्यग्रन्थस्यापि अयमेव आशयः इति कैयटः वदति। अत्र या पूर्वमुक्ता सा असौ अनुमाने प्रतीयते इति यः प्रदीप ग्रन्थः तस्मिन् विषये नागेशभट्टः कथयति। अधः शब्द इदमर्थः इति न पौनरोक्तमिति भावः। या पूर्वम उक्ता सा असौ अनुमानेन प्रतीयते। अधः शब्दस्य असौ इत्यर्थः। या पूर्वमुक्ता असौ अनुमानेन प्रतीयते इत्यनेव स्यात्। सा असौ अनुमानेन प्रतीयते अधः शब्दस्य प्रयोगः कथं वर्तते तस्मिन् विषये कथयति। अधः शब्दः इदमर्थकः। सा इदमर्थकः अर्थात् सा इयम् अनुमानेन प्रतीयते इत्यर्थः इति तस्य। अतः पौनरोक्तं न भवति। यतोहि तत्र असौ इति शब्दः अधः शब्दः तत् शब्दः तो विप्रकृष्टस्य वाचकः भवति। तो सः इत्यनेनैव तद् इति शब्देनैव विप्रकृष्टस्य ज्ञानं जातं। पुनः असौ इत्यस्य कथनस्य आवश्यकता का? फलतः अत्र पुनरुक्तिदोषः भवति। तस्य विषये कथयति। अत्र असौ इति यः प्रयोगः वर्तते अतः शब्दस्य सः इदमर्थकः तत्र वर्तते। अतः तत्र पौनरुक्तिः न भवति इत्यर्थः। तत् शब्द व्यवहितोत्तर वर्ति अधः शब्दः। तत् शब्दाव्यवहितोत्तर वर्ति अत्र अधः शब्दः प्रसिद्धार्थकः। सा क्रिया असौ अतीव प्रसिद्धा इति एवमेव अधः शब्दः प्रसिद्धार्थको भी भवति इति मत्वा अत्र
अयं प्रयोगः कैयटेन विहितः इत्यपि व्याख्यानं भवितुमर्हति एतस्य। अधुना तत्र प्रश्नः भवति, यतोहि सा असौ अनुमानगम्या इति भाष्यपङ्क्तिः, तर्हि भाष्यकारः पृच्छति को असौ अनुमानः। अत्र प्रयोगाणां वैचित्र्यं दृश्यते। नागेशभट्टः पूर्वं विशेषशब्दस्य नपुंसकलिङ्गत्वेन प्रयोगं कृतवान्। अत्र भाष्यकारः प्रत्यक्षः, अनुमानम्, उपमानं, शब्दः एवं प्रमाणेन गणना भवति। अनुमानं प्रमाणम् इत्युच्यते। अत्र भगवान् भाष्यकारः कथयति कः असौ अनुमानः, पुल्लिङ्ग शब्दस्य प्रयोगं विदधाति। एतस्य प्रयोगसङ्गतिः कथं स्यात् इत्यस्मिन् विषये कैयटः सम्यक् व्याख्याति। कः शब्दः, कथं भूतः अनुमानशब्दः पुल्लिङ्गः भवति, कथं भूतः अनुमानशब्दः नपुंसकलिङ्गः भवति। एतस्य विचारं विधायैव अत्र शङ्कां प्रकटयितुं कश्चन शक्नोति। यो भावे लुट् स नपुंसकः अनुमीयते इति अनुमान। अनुपूर्वक मा माने धातो यदा लुट् प्रत्यय क्रियते तदा अनुमान शब्दः नित्य नपुंसकलिङ्गः भवति, भावे अर्थे लुटि सति। किन्तु अन्यत्र तु अविधेय वशात् अनियतलिङ्गः। अन्यर्थात् यदा करणे लुट् क्रियते, कर्मणि लुट् क्रियते, तदा अनियतलिङ्गः भवति। अन्युमन्यते यः, अनुमीयते यः सः अनुमानः। अत्र कर्मणि लुट् प्रत्ययः यदा अनुमान शब्दः पुल्लिङ्गः भवति। एवमेव तत्र यदा कर्म स्त्री या स्त्रीलिङ्गः शब्दः भवति या स्त्रीर्थः भवति तदा अनुमाना इत्यपि स्यात्। एवं अनुमान शब्दः यदा कर्मणि लुट् प्रत्ययः अनुमीयते ज्ञायते अनेन तत् अनुमानं सः अनुमानः इत्यपि अनुमानं प्रमाणं। प्रमाणस्य तत्र लिख्यात् अनुमान प्रमाणित्य भवति। अथवा अत्र मन अवबोधने इति धातु अनुमन्यते सम्यक् अवबोध्यते अनेन सः अनुमानः। एवं रूपेण अनुपूर्वक मन धातोः यदा तत्र भावे घय प्रत्ययः क्रियते तदा अनुमानः इत्येव भवितुमर्हति। सैव अर्थः तस्यापि स्यात्। एवं रूपेण अनुमानः इत्यस्य प्रयोगस्य सिद्धिः भगवता तत्र आचार्येण प्रदीपकारेण कैयटेन कृतं वर्तते। अत्र यद्यपि अत्र यो भावे लुट् स नपुंसकः इति कथनस्य आशयः कथं स्यात्, अनुमीयते इति अनुमानम् इति कथनेन प्रमाणस्य ज्ञानं न स्यात्। प्रमीयते सम्यक् ज्ञायते वस्तुतत्त्वम् अनेन तत्प्रमाणम् इति रीत्या अत्र प्रमाण शब्दः करणे ल्युड् प्रत्ययान्तः। अतः अनुमान शब्दोपि करणे ल्युड् प्रत्ययान्तः। तर्हि भावे लुट् इति कथनस्य कः आशयः? अत्रोच्यते भावे विल्युट् भवति, करणे तथा च करणे लुट् इति भावः। अतः करणे लुट् इति भवति। यत् अथवा इत्यनेन घय प्रत्ययान्तम् अनुमान शब्दम् अत्र साधितवान् प्रदीपकारः तस्मिन् विषये
अत्र वक्ति नागेशः तथा भवितुम् अर्हति कदाचित्, किन्तु अत्र तादृशस्य भावघयन्तस्य अनुमानशब्दस्य अत्र ग्रहणं नास्ति। अतः कथञ्चित् एतदपि संभवं तत्र भवितुम् अर्हति। फलतः प्रौढिकथनम् इदं वर्तते। अग्रे भाष्य ग्रन्थः वर्तते, इह सर्वेषु साधनेषु सन्निहितेषु कदाचित् पचति इत्येतद् भवति कदाचित् न भवति। यस्मिन् सन्निहिते पचति इत्येतद् भवति सा नूनं क्रिया, अथवा यया देवदत्ता इह भूत्वा पाटलिपुत्रे भवति सा नूनं क्रिया। अत्र क्रियायाः अनुमानेन ज्ञानं कथं भवति इति विषये अनुमान विषये चिन्तयति भाष्यकारः। यही सर्वेषु साधनेषु सन्निहितेषु, सर्वाणि साधनानि यदा सन्निहितानि भवन्ति तदा पचति इत्येतद् भवति प्रयोगः, कदाचित् न भवति। कदाचित् नाम तेषां साधनानां तत्र असन्निहितत्वात् पचति इति प्रयोगः न भवति। यस्मिन् सन्निहिते पचति इति भवति सा नूनं क्रिया। तो यस्मिन् विषये सन्निहिते, यस्मिन् सन्निहिते अर्थात यस्मिन् तादृश साधन समूहे सन्निहिते तत्र पचति इति प्रयोगः भवति, सा नूनं क्रिया। नूनं निश्चयेन सा क्रिया कथ्यते। अथवा एवं रूपेण यत्र यत्र तत्र समुचित साधन सन्निधानं तत्र तत्र पचति इति प्रयोगः, पचति इत्यादि प्रयोगः। यत्र यत्र तादृश सन्निधानाभावः तत्र तत्र पचति इति प्रयोगाभावः। एवं रूपेण तत्र व्याप्तिज्ञानं तथा क्रियते, तदा अनुमानं विधाय तादृशावस्था विशेषे क्रियेति व्यवहारः भवति इति वक्तुं शक्यते। अथवेत्यादिना किञ्चित् भिन्नं वदति, यथा देवदत्तः इह भूत्वा पाटलिपुत्रे भवति सा नूनं क्रिया। यथा कश्चन वाराणस्यां राजते, अनन्तरं तत्र प्रहरद्वयानन्तरं सः पाटलिपुत्रे भवति। तो वाराणसीतः पाटलिपुत्रपर्यन्तं यावान् मार्गः, तस्य मार्गस्य तत्र कथं तस्य प्राप्ति क्रियते, तत्र यया तत्र रीत्या तस्य पाटलिपुत्रस्य वाराणसीतः प्राप्तिर्भवति, सा रीतिः सा प्रक्रिया एव क्रियते इति कथ्यते, सा एव क्रिया। अतएव यया देवदत्तः हि भूत्वा पाटलिपुत्रे भवति सा नूनं क्रिया इति कथ्यते। एवं रूपेण तत्र अनुमानप्रकारः प्रच्छन्नरूपेण दर्शितः भगवता भाष्यकारेण। एतस्य व्याख्यानं विदधाति कैयटः, यस्मिन् वस्तुनि सन्निहिते सति पचति इत्येतत् प्रयुज्यते न असति सा क्रिया। यस्मिन् वस्तुनि सन्निहिते समुपस्थिते सति पचति इति प्रयोगः भवति, असति न भवति सा क्रिया। तत्र क्वचित् एवं भूतः अपि भाष्यपाठः वर्तते, यस्मिन् साधने सन्निहिते इत्यपि लिखितं वर्तते। यथा अत्र
सर्वेषु साधनेषु सन्निहितेषु इत्युक्तं वर्तते। क्वचित् एकवचनेन विधानं वर्तते यस्मिन् साधने सन्निहिते सति इत्यपि पाठः कस्यचित् वर्तते। तस्य कः अर्थः? कैयटः कथयति यस्मिन् सन्निहिते सति पचति तेतत् साधन विषये भवति सा क्रिया स्यादेतत्। जो यस्मिन् सन्निहिते सति पचित तेतत् साधन विषये भवति चेदन किंतु भिन्नताया अपि उपस्थितिर्भवति। सर्वेषु साधनेषु सन्निहितेषु अथवा यस्मिन् साधने सन्निहिते कोऽपि पाठः भवेत्, किंतु किमस्ति तत्र असन्निहितेष्वपि साधनेषु तत्र क्रियाः प्रयोगः दृश्यते। कथम्? अत्र कैयटः कथयति मृगतृष्णिका विषय जलगयानवति अपचत्येतत् असत्य विषयमेव ज्ञानमित्यस्य। यदा तत्र मृगतृष्णिका विषय जलज्ञानवत् पचति तेतत् असत्य विषयमेव ज्ञानम्। तात्पर्यं किं? तत्र क्वचित् तद्वस्तु सन्निहितं न भवति, तथापि तत्प्रयोगः भवति। यदा तत्र अतएव वैयाकरणाः बौद्धार्थे शक्तिं स्वीकुर्वन्ति। यथा एकं पद्यं वर्तते एष बन्ध्याः सुतो याति खपुष्पकृतशेखरः कुर्मक्षीरचयोस्नातः शशशृङ्गधनुर्धरः इति वाक्यं वर्तते। पश्यन्तु तावतत्र चेत् कस्याः सुतः भवति तर्हि सा बन्ध्या न भवितुमर्हति। एष बन्ध्याः सुतो याति इति वाक्यस्य बाह्यार्थः अप्रसिद्धः वर्तते। उत्पन्ने सुते बन्ध्यात्वाभावात्। एव खपुष्पकृतशेखरः। खपुष्पं नाम आकाशपुष्पम्। आकाशपुष्पस्य सत्यैव नास्ति, तर्हि मस्तके धारणं कथं तस्य स्यात्? खपुष्पकृतशेखरः इत्यस्यापि तत् खपुष्पस्य अभावात् तत्कृतशेखरत्वमपि न भवितुमर्हति। एवमेव कूर्मक्षीरचयस्नातः। कूर्मस्य क्षीरमेव न भवति, तर्हि चयस्य का कथा? तर्हि तदनन्तरं स्नानस्य का कथा? अतः एतस्यापि अर्थस्य पूर्णतया बाह्यर्थस्य अप्रसिद्धिः वर्तते। शशशृङ्गधनुर्धर। शशाणां शृङ्गाभावः सर्वथा शृङ्गाभावः वर्तते। तर्हि तस्य धनुः निर्माणं कथं सम्भवं? यदा धनुर्निर्माणं सम्भवं नास्ति तर्हि तद्धनुषः धारकत्वं कथं तस्य भवितुमर्हति? एतस्य सम्पूर्णस्य वाक्यस्य बाह्यार्थस्य अप्रसिद्धत्वात् अत्र कथम अर्थबोधः भवितुमर्हति? बाह्यार्थस्य प्रसिद्धत्वात्। एवमेव अत्रापि यदा तत्र वस्तु तत्र साधनेषु असन्निहितेषु तादृशप्रयोगस्य आपत्तिरेव न स्यात्। कथम अत्र तादृशः प्रयोगः इति प्रश्नः। अतएव अत्र द्वितीयं स्वरूपम् उपस्थाप्यते इत्यादिना अथवा यया देवदत्ता हि भूता पाटलिपुत्रे भवति सा नूनं क्रिया इति द्वितीयम् अनुमानस्वरूपं भगवता भाष्यकारेण अत्र प्रयुक्तं वर्तते। अथवेत्य देशान्तर प्राप्ति लक्षणेन कार्येण अबाधितेन क्रियाख्यं कारणम् अनुमीयते। यतो हि पाटलिपुत्र तत्र वाराणसीस्थः कश्चन
तत्र पाटलिपुत्रे कथं भवितुमर्हति। यावत् कामपि क्रियां नाश्रयति तावत् पाटलिपुत्रं न भवितुमर्हति, पाटलिपुत्रे न भवितुमर्हति। तस्माद्धेतोः यया रीत्या सह पाटलिपुत्रे भवति सैव रीतिः क्रियारूपा वर्तते। एवं अत्र देशांतर प्राप्तिलक्षणेन कार्येण अबाधितेन क्रियाख्यं कारणम् अनुमीयते। क्रियाख्यं कारणं किं? गमन रूप क्रियाख्यं कारणम् अत्र अनुमीयते। अत्र पुनः प्रश्नः भवति, ननु प्रत्यक्षा प्रवृत्तौ सम्बन्धग्रहणाभावात् कथं क्रिया विषयानुमानं प्रवर्तते। यदा तस्याः क्रियायाः प्रत्यक्षमेव न भवति, प्रत्यक्ष संबंधमेव अनुमानं भवति, तर्हि प्रत्यक्षस्य अप्रवृत्तौ तत्र व्याप्तिरूप संबंधस्य ग्रहणाभावात् कथम अत्र क्रिया विषयकस्य अनुमानस्य ज्ञानं भवितुमर्हति इति प्रश्नः उच्यते। अत्र दोषः नास्ति। धातुवाच्यस्य समूहस्य युगपद असन्निधानात् अप्रत्यक्षत्वे एकैकस्य क्षणस्य प्रत्यक्षत्वे बुद्ध्या तान् क्षणान् संकलय्य पचतीति प्रयुज्यते। धातुवाच्यस्य समूहस्य युगपद असन्निधानात्, यद् धातुवाच्यस्य समूहस्य एक क्षणावच्छेदेन तत्र सन्निधानं न भवति, अतः प्रत्यक्षत्वं सिद्ध्यति। तथापि एकैकस्य क्षणस्य प्रत्यक्षम्, एकैकस्य क्षणस्य प्रत्यक्षत्वं भवति एव। तो तान् क्षणान् बुद्ध्या संकलय्य, तान् क्षणान् बुद्धे संकलनं, बुद्धौ संकलनं विधाय तत्र पचति इति प्रयोगः भवति। तथैव अत्रापि यदापि एकस्मिन् क्षणे पचति इति प्रयोगः, यत्र एवं भूतापेक्षा क्रियते एकस्मिन् क्षणे एव पचति इति प्रयोगः कृतः भवति। तो तत्रापि सर्वेषां तादृशानाम् अवान्तरक्रियाणां तत्र एकस्मिन् क्षणे आरोपः क्रियते, आरोपात् तत्र एकस्मिन् क्षणे पचति इति प्रयोगः क्रियते। एवं रूपेण तस्यापि अनापत्तिः यत्र निराकृता वर्तते। यदापि एकस्मिन् क्षणे पचति इति प्रयोगः, तदा तत्र समूहरूपारोपणं, समूहरूपस्य आरोपणं तत्र क्रियते। कथम् आरोपणं सम्भवमत्र उच्यते। शब्दशक्तिस्वभावात् एकः क्षणः, तत्र एकः क्षणः सामान्यरूपेण धातुवाच्यः न भवति, अतएव तादृश समूह रूपस्यैव आरोपं विधायैव तत्र तथा ज्ञानं कर्तुं शक्यते। अत्र यद्यपि सामान्य में व्याख्यानं वर्तते, इति विषये किंचित् व्याख्यानमत्र नागेशभट्टेन एतस्य ग्रंथस्य विहितम्। यद्यपि भाष्यग्रन्थः एव अस्माभिः व्याख्येयः, तथापि क्वचित् एवं भूतः भाष्यग्रन्थः वर्तते यत् केवलेन भाष्यग्रन्थेन भाष्यतात्पर्यं सम्यक्तया नैवागच्छति। तत्र अतएव प्रदीपकारेण भूयान् विचारः प्रदीपग्रन्थे कृतः। एवमेव नागेशभट्टेन उद्योतग्रन्थे कश्चन अयं विषयः सम्यक्तया विचारितः। कैयटग्रन्थोऽपि तेन सम्यक्तया व्याख्यातः। अतः अनयोः ज्ञानं कदाचित् अधिकम् अपेक्षते। अतएव तत्र प्रदीपग्रन्थापि अनेन जनेन व्याख्यायते, एवमेव उद्योतग्रन्थो व्याख्यायते। अत्र यस्मिन् सन्निहिते इति यद् वर्तते तत् तस्य व्याख्यानं विदधाति
आचार्यः प्रदीपकारः यस्मिन् वस्तुनि सन्निहिते सति पचति इत्येतत् प्रयुज्यते न सति सा क्रिया। एतस्य व्याख्यानं यद्यपि जातम् अधुना तत्र उद्योतग्रन्थः व्याख्याते। ननु अनुपापकलिंग प्रश्ने कारक समवधान कालिक पचत्यादि व्यवहार व्यतिरेक प्रयोजक व्यतिरेक प्रतियोगित्व रूपम लक्षणम उक्तम न तु लिंगम इत्यतः तदपि सूचितम। अनुमापक लिंग प्रश्ने अनुमापकम लिंगम किम इति विषये कारक समवधान कालिक पचित्यादि व्यवहार व्यतिरेक प्रयोजक व्यतिरेक प्रतियोगित्व रूपम। अर्थात कारक समवधान कालिक पचति सह पचति साहित्येन कर्तृकारकम सह पचति देवदत्तः पचति इत्येव रूपेण तत्र कारक समवधान कालिक पचित्यादि व्यवहार तो इति व्यवहार व्यतिरेक प्रयोजक व्यतिरेक प्रतियोग तादृश व्यवहार व्यतिरेक प्रयोजक व्यतिरेक प्रतियोगी रूपम लक्षणम। अर्थात तादृश तत्र वस्तुनि सन्निहिते तत्र तत्र तादृशः पचिति इत्यादि प्रयोगः भवति असन्निहिते सति तादृश प्रयोगः न भवति इत्यर्थः इति रूपं तत्र उक्तं वर्तते। किन्तु अत्र लक्षणम् उक्तं वर्तते न तु लिंगम् उक्तं वर्तते। अर्थात अनुमापक लिंग प्रश्ने कारक समाधान कालिक पचिति इत्यादि व्यवहार व्यतिरेक प्रयोजक व्यतिरेक प्रतियोगितम लक्षणम् उक्तं वर्तते। किन्तु अत्र हेतुः कः अत्र हेतुर्नुक्तः हेतुं विना तत्र कथम् अनुमानं स्यात्। अतएव यस्मिन् सन्निहिते इत्येव रूपेण अत्र हेतुः प्रदत्तः। इतर भेद साधने लक्षणस्यैव लिंगत्वेपि लिंगांतर सूचनम इदम विमतम कारकेभ्यो विद्यते। बाधकाभावे कारक सत्ता काले अव्यवह्रियमाणत्वात् बाधकाभावे यद्यत् काले न व्यवह्रियते ततो विद्यते इति प्रयोगः। किं तात्पर्यम् एतस्य ग्रन्थस्य इतर भेद साधने लक्षणस्यैव लिंगत्वेपि इतर भेद साधने इतरस्मात् भेद साधने अयमस्मात् भिन्नः इति इतर भेद साधने लक्षणस्य कथं तत्र भिन्नः अस्मात् तत्र लक्षणात् तो लक्षणस्यैव लिंगत्वे लक्षणमपि लिंगं भवति अयमस्मात् भिन्नः एतस्य ज्ञानं कथं भवति एतस्वरूपत्वात् यत्र ते स्वरूपं तदत एतस्मात् भिन्नत्वम् एवं रूपेण ज्ञानं भवति। तो लक्षणमपि लिंगं कदाचित् भवति। अतः लिंगात्मर सूचनम इदं वर्तते विमतं कारकेभ्यो विद्यते। विमतमपि कारकेभ्यो भिन्नं भवति। बाधकाभावे कारक सत्ता काले अव्यवह्रियमाणत्वात् बाधकाभावे यद्यद् न ब्रूहीते तत्ततो विद्यते। अर्थात तेन शब्देन यस्य व्यवहारः न भवति सः तस्मात् भिन्नो भवति इत्यर्थः। यद्यपि प्रश्नः भवति अत्र ननु यस्मिन् साधने इति पाठे यद्यत् कारकस्यैव क्रियात्वं प्रतीयते तच्च विरुद्धम्। यस्मिन् साधने तत् यतो हि अत्र कारकस्यैव क्रियात्वं प्रतीयते तत्र साधनेषु कारकेषु सर्वेषु साधनेषु सन्निहितेषु यस्मिन् सन्निहिते अत्र तु साधनपदेन तत्र कारकस्य ग्रहणमिति कृत्वा अत्र कारकस्यैव क्रियात्वं सिद्ध्यति। अतएव यस्मिन् सन्निहिते इति साधने सन्निहिते साधन शब्दस्य तत्र उल्लेखः न कृतः वर्तते। यस्मिन् सन्निहिते पचति इत्यादि प्रयोगः इति व्यवहारः कृतः वर्तते अग्रे। अत्र कैयटेन व्याख्यातं मृगतृष्णिका विषय जलज्ञानवत् पचति चेतत् असत्य विषयमेव ज्ञानम्। तात्पर्यं किम्? ज्ञानं न वस्तु सत्ता साधकम्। ज्ञानं वस्तुना सत्ता साधकं न भवति। कथं?
असतः अपि ज्ञानं भवति। असद्वस्तु किं वर्तते, यथा अस्माभिः पूर्वमेव उक्तम् आसीत् तस्मिन् व्याख्याने, यथा एष बन्ध्या सुतो याति खपुष्पकृतशेखरा, अत्र एते सर्वे शब्दाः असदर्थस्य बोधकाः वर्तन्ते, अविद्यमानस्य अर्थस्य बोधकाः वर्तन्ते। अतएव अत्र तादृशप्रश्नः, तत्र ज्ञानं न वस्तु सत्ता साधकम्, असतोपि षट्शृंगादेः शब्द ज्ञान दर्शनात्। अतएव अत्र तादृश प्रयोगः कृतः वर्तते। देशान्तर प्राप्ति लक्षणेन कार्येण अबाधितेन क्रियाख्यं कारणम् अनुमीयते इति व्याख्यातवान् कैयटः। तस्य व्याख्यानं विदधाति यत्र संयोगज भिन्नः संयोगः क्रियाजन्यः कारकजन्यत्वे सति जन्यत्वात् इति। तो संयोग भिन्न संयोगज भिन्न संयोगः, अत्र अनुमानाकारः। संयोगज भिन्न संयोगः क्रियाजन्यः, तो संयोगज भिन्न संयोगः इति पक्षः, क्रियाजन्यः इति तत्र साध्यं, कारकजन्यत्वे सति जन्यत्वात् इति हेतु। एवं रूपेण अनुमानाकारः अत्र प्रदर्शितः, जनता इति प्रयोगः। संयोगस्य क्रियामात्रोपलक्षकत्वं, संयोगस्य संयोगः क्रियामात्रस्य उपलक्षकः भवति इति ज्ञातव्यम्। तत्र कथं क्रियाफलमात्रोपलक्षकं भवति संयोगः, यतो हि फलानुमेया क्रिया, क्रियायाः ज्ञानं फलेनैव भवति। यथा वाराणसीतः पाटलिपुत्रे तिष्ठति देवदत्तः, गमनक्रियां विना तथा स्थितस्य पाटलिपुत्रे न भवितुमर्हति। अतएव पाटलिप्राप्तरूपफलेन, पाटलिपुत्रप्राप्तिरूपफलेन अत्र गमनक्रियायाः अनुमानं भवति इति तात्पर्यम्। तो संयोगस्य क्रिया फलमात्रोपलक्षकत्वं बोध्यं, फलानुमेया क्रिया तात्पर्यम्। एतेन पचत्यादिषु अस्य हेतोः असंभवः, अतः पचत्यादि स्थलेषु अयं हेतुः संभवः नास्ति इति यस्य कथनमासीत् तत् अपास्तं, तथा भवितुमर्हति। अत्र या पंक्तिः वर्तते प्रदीपकारस्य, यत् ननु प्रत्यक्षा प्रवृत्तौ संबंध ग्रहणाभावात्, तो संबंध ग्रहणाभाव इति विषये तत्र प्रश्नः भवति। फलव्यापारयोः जन्य जनक भाव गृहे सति, धात्वर्थः कः, फलव्यापारयोः धातुः आश्रयेत् विना स्मृतः इति नियमस्य सत्त्वात् धातोः शक्तिः फले व्यापारे च वर्तते। तो फलव्यापारयोः जन्य जनक भाव गृहे सति कार्येण कारणानुमानं स्यात् स एव दुर्घटः। तत्र कथं, तत्र प्रत्यक्षस्य अभावः, यावत् प्रत्यक्षः न भवति तथा भवति। एवं रूपेण एतस्य व्याख्यानं वर्तते। अत्र नागेशभट्टः अत्र एतस्य अनुमानकारमपि अत्र प्रदर्शितवान्। तत्र अनुमानाकारः कीदृशः, अनुमानं तैवम् उत्तरदसंयोगादिफलं कारणजन्यं कार्यत्वात् इत्यनुमानकारः तै प्रदर्शितः। तच्च कारणं कीदृशं भवेत्, प्रसिद्धातिरेक इतर बाध बलात् क्रियारूपमेव सिद्ध्यति। एवं रूपेण भाष्यस्य तात्पर्यम् एतैः तत्र अनेन भगवता नागेशेन कृतं वर्तते। इत्थम् एतादृशः विचारः अत्र आगच्छति, अग्रे विचारः भवति। एते पचादयः धातवः
क्रियायाः बोधकः कथं भवन्ति, कथं च क्रियावाचित्वम् अर्थः आगच्छति, एतस्मिन् विषये तत्र अग्रे विचारः भविष्यति। अधुना अत्रै विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।